श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 100 केशादिपादवर्णनम्। अग्रे पश्यामि तेजोनिबिडतरकलायावली लोभनीयं पीयूषाप्लावितोऽहं तदनु तदुदरे दिव्यकैशोरवेशं तारुण्यारम्भरम्यं परमसुखरसास्वादरोमाञ्चिताङ्गैः आवीतं नारदाद्यैः विलसतुपनिषत्सुन्दरी मण्डलैश्च नीलाभं कुञ्जिताग्रं घनम् अमलतरं संयतं चारुभङ्ग्या रत्नोत्तं साभिरामं वलयितम् उदयचन्द्रकैः पिञ्छजालैः मन्दारस्रङ्निवीतं तव पृथुकबरीभारम् आलोकयेऽहं स्निग्धश्वेतोर्ध्वपुण्ड्राम् अपि च सुललितां फालबालेन्दुवीधीं हृद्यं पूर्णानुकम्पार्णवमृदुलहरी चञ्चल भ्रूविलासैः आनीलस्निग्धपक्ष्मावलिपरिलसितं नेत्रयुग्मं विभोते सान्द्रच्छायं विशालारुणकमलदलाकारम् आमुग्धतारं कारुण्यालोकलीला शिशिरितभुवनं क्षिप्यतां मयि अनाथे उत्तुङ्गोल्लासिनासं हरिमणिमुकुरप्रोल्लसत् गण्डपाळी व्यालोलत् कर्णपाशाञ्चित मकरमणिकुण्डल द्वन्द्वदीप्रम् उन्मीलत् दन्तपङ्क्ति स्फुरदरुणतरच्छाय बिम्बाधरान्तः प्रीतिप्रस्यन्ति मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृता शोणपाणिप्रवाळेनोपात्तां वेणुनाळीं प्रसृतनखमयूखाङ्गुली सङ्गशारां कृत्वा वक्त्रारविन्दे सुमधुरविगसद् रागमुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीथीम् उत्सर्पत् कौस्तुभश्रीतदिभिररुणितं कोमलं कण्ठदेशं वक्षश्रीवत्सरम्यं तरलतरसमुद्दीप्रहारप्रतानं नानावर्णप्रसूनावलि किसलयिनीं वन्यमालां विलोलल्लोलम्बां लम्बमानाम् उरसि तव तथा भावये रत्नमालाम् अङ्गे पञ्चाङ्गरागैः अतिशयविगसत् सौरभाकृष्टलोकं लीनानेकत्रिलोकी विततिमपि कृशां बिभ्रतं मध्यवल्लीं शक्राश्मन्यस्त तप्तोज्ज्वलकनकनिभं पीतचेलं दधानं ध्यायामो दीप्तरश्मिस्फुटमणिरशना किङ्गिणी मण्डितं त्वाम् ऊरू चारू तवोरू घनमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभं विशङ्क्य ध्रुवम् अनिशमुभौ पीतचेलावृताङ्गौ आनम्राणां पुरस्तात् न्यसनधृतसमस्तार्थपाळी समुद्गच्छायं जानोद्वयं च क्रमपृथुलमनोज्ञे च जङ्घे निषेवे
मञ्जीरं मञ्जुनादैरिव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जत् प्रणतजन मनोमन्दरोद्धारकूर्मम् उत्तुङ्गादाम्रराजन् नखरहिमकरज्योत्स्नया चाश्रितानां सन्तापध्वान्तहन्त्रीं ततिम् अनुकलये मङ्गलाम् अङ्गुलीनां योगीन्द्राणां त्वदङ्गेषु अधिकसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाथ ते पादमूलम् नित्यं चित्तस्थितं मे पवनपुरपते कृष्णा कारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्द सन्दोहलक्ष्मीम् अज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथ क्षमेधाः स्तोत्रं चैतत् सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यम् योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्षद्युतरुकिसलयं नाथ ते पादमूलम् नित्यं चित्तस्थितं मे पवनपुरपते कृष्णा कारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्द सन्दोहलक्ष्मीं हृत्वा निःशेषतापान् प्रदिशतु परमानन्द सन्दोहलक्ष्मीं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द श्री पोन्नुगुरुवायूरप्पने शरणं आनंद चिन्मयने शरणं श्री चोटानिक्कर भगवती अम्मये शरणं नारायण अखिल गुरो भगवन्नमस्ते नारायण अखिल गुरो भगवन्नमस्ते नारायण अखिल गुरो भगवन्नमस्ते।